वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। साक्षात्कृतं दयानन्दं परमार्थस्वरूपिणं तत्त्वज्ञानप्रशास्तारं प्रणतोऽस्मि परं पदम्। वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। येनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तमा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। अल्पाक्षरम् असन्दिग्धम् सारवद्विश्वतोमुखम् अल्पाक्षरम् असन्दिग्धम् सारवद्विश्वतोमुखम् अस्तोभम् अनवध्यम् च सूत्रम् सूत्रविदो विदुः अस्तोभम् अनवद्यम् च सूत्रम् सूत्रविदो विदुः उक्तानुक्तदुरुक्तानाम् चिन्ता यत्र प्रवर्तते उक्तानुक्तादुरुक्तानां चिन्ता यत्र प्रवर्तते तम् ग्रन्थम् वार्तिकम् प्राहुः वार्तिकज्ञा मनीषिणः तं ग्रन्थं वार्तिकं प्राहुः वार्तिकज्ञामनीषिणः प्रत्यया शिवसूत्राणि आदेशा आगमस्तथा प्रत्ययाशिवसूत्राणि आदेशा आगमस्तथा धातुपाठो गणपाठ उपदेशाः प्रकीर्तिताः धातुपाठो गणपाठ उपदेशाः प्रकीर्तिताः अथ तृतीयोऽध्यायः प्रथमः पादः तृतीयोऽध्यायः प्रथमः पादः सूत्र षड्विंशतितम सूत्रम् हेतुमति च हेतुमति च खण्ड्वादिभ्यो यक् खण्ड्वादिभ्यो यक् कुपोधूपविच्छिपनिपनिभ्य आयः कपोधूपविक्षिपणिपनिभ्य आयः ऋतेरियङ् ऋतेरियं कमेर्णिङ् कमेर्णिम् आयादय आददातु चेवा आयादय आर्धधातुके वा सनाद्यन्तादातवः सुनाद्यन्ताधातवः जतासीर्लटोः यथासीलृलुटोः बिब्बकुलं लेटि सिद्बहुलं लेटि दास्प्रत्ययादाममन्त्रे लिटि आस्प्रत्यया धाममन्त्रे लुटि इजादेश्च गुरुमतो नृच्छः इजादेश्च गुरुमतो नृच्छः तया यासश्च ययायासश्च उषविदजागृभ्योऽन्यतरस्याम्
उषवीदजागृभ्योऽन्यतरस्याम् बीह्री भ्रूहुवां श्लुवच्च भीह्रेभ्रेहुवां श्लुवच्च त्रञ्चानुप्रयुज्यते लिटि चानुप्रयुज्यते रटे विदां कुर्वन्त्वित्यन्यतरस्याम् इदं कुर्वन् त्वत्यन्यतरस्याम् अभ्युत्सादयां प्रजनयां चिकयां रमयामकः पावयां क्रियाद्विदामकृन्निति छन्दसि अभ्युत्सादयं प्रजानयं चिकायां रमयाम कः पावयां क्रियाविदामक्रान्निच्छन्दसि श्रीलुङि क्लीनुङि श्लेषेसि च हेहेसि च शलैकपदादनिटक्सः कायिकपदाणिताक्षः दिशालिङ्गने दिश आलिङ्गने न दृशः यादृशः निशीदृसृभ्यः कर्तरी छङ् निःश्रीदृस्तृभ्यः कर्तरिच्छन् विभाषाधेक्ष्योः विभाषाध्येक्ष्वयोः कुपेश्छन्दसि तेश्छन्दसि वाभ्राशब्लाश ब्रह्मक्रमु क्लमुत्रसि त्रुटिलशः ब्राशब्लाशब्रमुक्रमुक्लमुत्रसि त्रुटिलशः यशोनुपसर्गात् यशोनुपसर्गात् संयसश्च यशश्च न्याजनोर्जा ज्ञाजनोर्ज निदेर्गुणः विधिर्गुणः ओतश्यनि कोटश्यनि अन्निदितां हलौपदायाः इति निदितां हलोपदायाः ङिति प्रगीर्या वै व्यदि वष्टि विचति भृश्चति पृच्छति भृजतीनां इति च ग्रहीज्या वै व्यधि वष्टि विच्छति वृश्चति पृच्छति बृज्जतीनां ङिति च क्षमामष्टानां दीर्घश्यनि क्षमामष्टानं दीर्घश्यनि अन्निदितामलः उपदायाः इति एतत् सूत्रं पर्यन्तं दृष्टवन्तः वाभ्राशब्लाशक्रमो एते अत्र एतस्मिन् सूत्रे त्रयः धातवः दिवादिगणधातवः वा इति अत्र विकल्पः उच्यते शन् प्रत्ययस्य अतः शन् प्रत्ययविकल्पेन भवति शप् प्रत्ययः अपि भवति अतः रूपद्वयम् यशोनुपसर्गात् अनुपसर्गिक यस् धातोः शन् प्रत्यय विकल्प्यते अतः अनुपसर्गात् यसः अपि रूपद्वयम् यसः यस् धातोः अपि रूपद्वयम् संयसश्च इति सूत्रेण यद्यपि अत्र अनुपसर्गात् इति उक्तं तथापि सम् उपसर्गिकविषये अत्र नियमनं कृतं सम् उपसर्गिक यस् धातोः अपि शन् प्रत्ययः विकल्प्यते अतः रूपद्वयम् अत्रापि न्याजनोर्जा इति सूत्रेण न्या इति न्याधातुः नवमगणे क्रियादिगणे वर्तते ज्या धातुः अस्मिन् गणे एव दिवादिगणे एव चित् प्रत्ययपरे जन् धातोः स्थाने ज्या आदेशः भवति जन् आत्मनेपदे धातुः अतः ज्या प्लस् शन् प्लस् ते जायते जायेते जायन्ते इति रूपाणि मिद् धातुः अपि अस्मिन् गणे वर्तते शन् प्रत्ययपरे कथम् अङ्गकार्यं भवति अङ्गकार्यं चित् प्रत्ययः सार्वधातुक अपि नित्वत् भवति अतः अङ्गकार्यं न भवति किन्तु एतेन सूत्रेण विधेः सार्वधातुक विधेः सार्वधातुक प्रत्यये परे सार्वधातुक अथवा आर्धधातुक प्रत्यये परे विधेर्गुणः मिद् धातोः उपदा वर्णः ह्रस्वैकारः तस्य गुणादेशः भवति विधेर्गुणः इति सूत्रेण विशेषसूत्रं मिद् धातोः अङ्गस्य गुणः भवति कदा भवति शिति प्रत्यये परे तदा सार्वधातुक प्रत्यये शिति प्रत्यये
चित् प्रत्ययः सार्वधातुकः एव किल, अतः सार्वधातुकप्रत्यये परे एव भवति शिति इति उक्त्वा इति उक्तमस्ति। अतः शिति प्रत्यये परे शिति इति सार्वधातुकप्रत्यये परे निधातोः गुणाङ्गकार्ये भवति। शप् भवति चेदपि भवति, शन् प्रत्यये परे अपि भवति, किन्तु शप् अत्र नास्ति। कुत्रचित् भवति चेत् शित् कोऽपि प्रत्ययः भवतु, चित् प्रत्ययः अङ्गकार्यं भवति। 7382 अङ्ग अधिकारे वर्तते, अङ्गकार्यं भवति। ओतश्यनि इति सूत्रेण अत्र एतत् स्मर्तव्यं ज्ञातव्यम्, ओतः अतो ओदितः, तयोः भेदः अस्ति। ओदितः इत्युक्ते धातोः ओकारः इत्वररूपेण अस्ति। सः धातुः यदि ओकारः ओकारः इत् वर्ण इत् रूपेण अस्ति तर्हि धातुः ओदित धातुः भवति। किन्तु अत्र ओतः इति यस्मिन् धातौ ओकारः अन्ते अस्ति, धातोः अन्ते, यथा दो शो इत्यादि धातवः, एतेषु धातुषु कोऽपि अनुबन्धः नास्ति। अतः दो शो इति एते ओकारान्तदाताः शनिप्रत्यये परे ओकारस्य लोपः भवति। शनि प्रत्यये परे एव। दिवादिगणे चत्वारः दाताः एव सन्ति, तेषां रूपाणि अस्माभिः दृष्टम्। अनन्तरम् अनिदिताम् इत्युक्ते ये धातवः न इदित् धातवः, अनिदिताम्, न इदित् अदित्, अनिदित् अनिदित् अलन्त अनिदित् धातोः उपदानकारस्य चित् ङित् प्रत्यये परे उपदानकारस्य लोपः भवति। अनिदित् इति उक्त्वा इदितोः विषये, इदित् धातोः विषये एतत् सूत्रम्, एतस्य सूत्रस्य प्रसक्तिः न भवति। एतत् इदित् धातोः विषये अस्य सूत्रस्य प्रसक्तिः न भवति, अनिदित् धातोः एव। अनिदित् इति उक्त्वा तत्र धातोः उपदा नकारः अस्ति। उपदा नकारः न तु केवलं नकाररूपेण, किन्तु कोऽपि अनुनासिकरूपेण तत्र भवितुम् अर्हति। कोऽपि अनुनासिकवर्णरूपेण ञकारः नकारः इति यदि उपदावर्णः अनुनासिकवर्णः तर्हि एतत् ज्ञातव्यं, सः दन्त्यनकारः एव। नकारः एव येन सूत्रेण रूपपरिवर्तनं किञ्चित् रूपपरिवर्तनं नकारस्य भूत्वा अभवत् भवति, तेन तत्र नकारः दन्त्यनकारः न दृश्यते, तस्मिन् स्थाने अन्यवर्णः, अन्य अनुनासिकवर्णः दृश्यते। यथा तालव्यवर्णः तत्र अस्ति रञ्जिति धातौ तत्र तालव्य अनुनासिकवर्णः अस्ति, तत्र एतत् ज्ञातव्यं, तत्तु दन्त्यनकारः एव सन्धिसूत्रेण नकारः परिवर्तनं, नकारस्य परिवर्तनं तत्र सन्धिसूत्रेण भवति, तेन दन्त्यनकारः न दृश्यते। यद्यपि न दृश्यते, दन्त्यनकारः अस्ति इति ज्ञातव्यम्। इत्युक्ते सन्धिकार्याणि त्रिपादिकार्याणि अन्ते एव भवति, प्रक्रियायाः अन्ते एव, आरम्भे न। अतः प्रक्रियायाः आरम्भे पदावर्णः नकारः इति ज्ञातव्यम्। नकारः वर्णः एव अस्ति इति ज्ञात्वा प्रक्रियायां यानि सूत्राणि वर्तन्ते तेषां
प्रसक्तिः भवति तत् तत् त्रिपादिसूत्रानन्तरं प्रक्रिया भवति पूर्वमेव अतः त्रिपादिसूत्राणि तु अन्ते एव भवति न तु पूर्वम् अतः पूर्वं नकारस्य पूर्वम् उपधावर्णः नकारः एव इति ज्ञातव्यम् बहवः धातवः सन्ति एतावत् कम्प् इति तत्तु इति धातुः इति धातोः अपि विषये अपि पश्यतु तत्रापि नुम् अहं कृत्वा अनन्तरं किं भवति कपि इति धातुः इति धातुः इति त्वा नुम् भवति अनन्तरं अपदान्तनकारस्य अनुस्वारादेश अनुसार आदेश अनन्तरं परस्वरः तेन कम् इति भवति नकारस्य कम् इति रूपपरिवर्तनं भूत्वा मकारः भवति यद्यपि मकारः अस्ति तथापि नकारः इति ज्ञातव्यं यदि किमपि सूत्रं सपादसप्ताध्याये वर्तमान सूत्रं किमपि सूत्रस्य प्रसक्तिः भवति तर्हि पदा वर्णः दन्त्यनकारः एव इति कृत्वा कार्याणि कर्तव्यानि तदेव अर्थः अतः अनिदित् अलन्तधातोः उपदा नकारस्य चित् ज्ञित् प्रत्यये परे प्रत्ययः यः प्रत्ययः परः भवति सः यदि चित् वा ज्ञित् वा भवति तर्हि पदानकारस्य लोपः अङ्गकार्यं भवति एतत् सूत्रं बहुत्र अस्य सूत्रस्य प्रवर्तनं प्रसक्तिः अस्ति अतः सम्यक् ज्ञातव्यं 6424 अनन्तरम् अस्ति गृहीत्या इति अत्र ये धातवः अस्मिन् सूत्रे उक्ताः ते सर्वे सम्प्रसारणधातवः इति ज्ञातव्याः एते धातवः सम्प्रसारणधातवः इति ज्ञातव्यम् पूर्वसूत्रमस्ति षष्ठाध्याये प्रथमपादे पूर्वसूत्रं पञ्चादशसूत्रं तदपि यजादीन इति तत्रापि केचित् धातवः सन्ति ते अपि सम्प्रसारणधातवः एव अतः एते सम्प्रसारणधातवः तेषु व्यदि इति एषः धातुः एव दिवादिगणस्य धातुः यदि अन्ये धातवः अन्येषु गणेषु वर्तन्ते अतः अत्र चिन्ता नास्ति यदि इति एषः एव धातुः दिवादिगणे वर्तते तस्य लट् रूपं किं लट् रूपं यद् प्लस् शन् प्लस् लट्लकार प्रथम पुरुष एकवचन रूप शिति प्रत्यये शिति इति शन् प्रत्ययः शित् प्रत्ययः सार्वधातुक प्रत्ययः किन्तु अपित् अत्र पकारः इत्वर्णः पकारः नास्ति अतः अपित्वात् ङित्वत् भवति अतः एतेन सूत्रेण ङिति प्रत्यये परे अतः सार्वधातुकम् अपित् ङित्वत् भवति अतः ङित् प्रत्ययः इति मत्वा यद्धातोः सम्प्रसारणं भवति सम्प्रसारणं कस्य भवति यणः स्थाने इक् आदेशः एव सम्प्रसारणः अत्र द्वौ यन् वर्णौ स्तः वकारः यकारः कस्य सम्प्रसारणं भवति यकारस्य तु वकारस्य एतावदेव कर्तव्यं परनिमित्तात् किञ्चित् कार्यं भवति कुत्र भवति अङ्गस्य अन्ते अथवा उपदा अथवा तस्य उपदा इति एव कार्यं भवति न तु दक्षिणतः कार्यं भवति किल वामतः फ्रम् रैट् सैड् वामतः एव कार्यं करणीयम् अतः यकारः अस्ति यन् वर्णः तस्य स्थाने इक् आदेशः भवति यः इक् आदेशः भवति तस्य
संप्रसारणसंज्ञा अपि अस्ति तेन संप्रसारणा च इति सूत्रेण इकारात् परः अच् वर्णः अस्ति अचि परे पूर्वपरयोगस्थाने संप्रसारणम् इत्युक्ते इकारः तदेव संप्रसारणम् अत्र तस्य आदेशः भवति तेन अकार प्लस् इ पि अनन्तरम् एतत् अन्य प्रश्नः भवति अकारस्य सम्प्रसारणं भवति वा न भवति किमर्थं न भवति सम्प्रसारणे परे सम्प्रसारणं न भवति यदि सम्प्रसारणवर्णः परः भवति पूर्वस्य वर्णस्य यन् वर्णस्य सम्प्रसारणं न भवति 6137 तेन विद्यति एव इति रूपम् अवगम्यते यस् Yes. ग्रहीज्या वै विधि वष्टि विचति वृश्चति पृच्छति भृज्यति न इति षष्ठी विभक्ति बहुवचनम् एते तत्र धातवः उक्ताः एतत् एतत् स्थानि एतत् स्थानि षष्ठी विभक्ति बहुवचनं किल अतः अत्र एतस्य धातोः अत्र किं वदामि षष्ठीविभक्ति बहुवचनम् अतः स्थानिनः अत्र ग्रही इति उक्ते तत्तु एतत् अपि स्मर्तुं द्रष्टव्यं किञ्चित् यदि अस्ति यदि इति परे सम्प्रसारणं भवति कुत्र भवति एतेषु धातुषु यः यन् वर्णः सः एव स्थानी भवति न तु धातवः स्थानिनः एतेषु धातुषु यः यन् वर्णः अस्ति सः एव स्थानी तस्मिन् स्थाने अत्र षष्ठी विभक्ति अस्ति इत्युक्ते एतेषां धातूनाम् इति प्रत्यये परे सम्प्रसारणं भवति इति ज्ञातव्यम् एतेषां धातूनां षष्ठी विभक्ति तत्र धातौ यः यद्वर्णः सम्प्रसारणम् इति उक्तमस्ति किल सम्प्रसारण अनुवृत्तिरूपेण आगच्छति सम्प्रसारणं कुत्र भवति यनः स्थाने एव अतः धातु यः वर्णः यन्वर्णः तस्य स्थाने इक् आदेशः भवति तदेव सम्प्रसारणम् अतः पश्यतु वृत्ति कथं लिखितं वृत्ति कथं लिखिता इति काशिकारस्य वृत्ति ग्रह उपादाने ज्या वयोहानो वेङ्यो मयि व्यदर्थाडने वशकान्तो व्यच व्याजीकरणे वो भ्रष्टु चेदरे प्रत्यङीप्सायां भ्रश्च पाके इति एतेषां धातूनाम् अत्र स्थानी इति न उक्तम् एतेषां धातूनां नीति न तु नीति इति प्रत्यये परतः चकारः अस्ति अतः पूर्वसूत्रात् चित् अपि अनुवृत्तिरूपेण आगच्छति किति च इति च सम्प्रसारणं भवति सम्प्रसारणम् इति उक्त्वा तत्र उक्तमस्ति यनः स्थाने इक् आदेशः इति अतः यन् एव स्थानी इक् आदेशः यनः स्थाने इक् आदेशः अवगम्यते yes when you write the vritti if you write your own vritti should not write dhatunam sthane cannot say like ikah sthane achi pare we say so ikah sthane here we cannot say because sthani would be n letter that will be replaced by adesha ik that is what samprasaranam is therefore etesham dhatunam just mentioning for these dhatus that sense for these dhatus samprasaranam will happen etesham dhatunam so it is not sthani shashti
is like a Samandha Shashti. So we can say एतेषां धातूनां अथवा धातुषु अपि वक्तुं शक्यते धातूनां तत्त्व इति षष्ठी विभक्ति अथवा शेषे षष्ठी धातूनां सूत्र सूत्र शेषे षष्ठी एतेषां धातूनाम् इति प्रत्यये परे सम्प्रसारणं भवति अन्तिमसूत्रमस्ति शमामष्टानां शनि एतदपि कृपया भवान् पठतु प्लीज रीड समष्टानां दीर्घः शनि शमां षष्ठी त्रीणि अष्टानां षष्ठी त्रीणि दीर्घः एकम् एकं शनि सप्त एकम् अत्र शमाम् अष्टानाम् इत्युक्ते अष्ट धातवः शमाम् शम् शमाम् शमाम् इति षष्ठी विभक्ति शमाम् अष्टानां शम् शमादीनाम् इति अर्थः शमा शम् धातुः शम् धातोः आरभ्य ये धातवः अष्टधातवः सन्ति ते शमादिगणानां धातूनां शमादि अन्तर्गण धातूनां इति षष्ठी विभक्ति स्थाने षष्ठी तेषां किं भवति पठतु सम्पूर्णसूत्रम् अङ्गस्य श्यामामष्टानां दीर्घः शनि सूत्रप्रभेदः विधिसूत्रं वृत्तिः शमादीनाम् अष्टानां दीर्घो भवति शनि परतः. Meaning, dhatus of Shamadi Antargana of the Divad Gana becomes Dirga when followed by Shyan Pratyaya. शन निमित्तं भवति परनिमित्तम् अतः सप्तमी तस्मिन् इति निर्दिष्टे पूर्वस्य इति परिभाषया पूर्वमेव अङ्गकार्ये भवति तत्र तदेव स्थाने शमाम् अष्टानाम् इति शम् आदीनां धातूनां दीर्घः भवति तत्र दीर्घः इति उक्त्वा दीर्घः कुत्र भवति आदेशः दीर्घादेशः वदतु अचश्च इति परिभाषा अस्माभिः दृष्टं कुत्र अस्ति अचश्च we have seen is in 2414 not 2414 in 14 we have uchchaihi udatah nichaihi anudatah samahara swaritah then we have 1426 or something that sutra I think 14 not 14 not 14 sorry कुत्र अस्ति अचश्च इति परिभाषा not 14 sorry it is उच्चैः उदातः नीचैः अनुदातः समाहारः स्वरितः कुत्र उक्तमस्ति the sutra is I think 1-3 no not 1-3 just 1-2 section yeah sorry 1-28 yes 1-28 ऊकारो जस्व दीर्घ पृतः 1-27 1-28 then 1-29 उच्चैः उदातः then नीचैः अनुदातः समाहारः स्वरितः
तत्र अस्ति अचश्च 1 to 28 अचश्च इति परिभाषा सूत्रं तत्र उक्तमस्ति ह्रस्वः दीर्घः इति उक्त्वा यत्र आदेशः भवति तर्हि अचरस्थाने एव भवति इति ज्ञातव्यम् अतः दीर्घः इति अत्र उक्तमस्ति अतः शं धातोः उदाहरणार्थं शं धातोः दीर्घादेशः भवति शम् अत्र कः अच् वर्णः अ अस्ति सः एव एकः एव अच् अस्ति तस्य दीर्घादेशः किल अकार of sham will take दीर्घादेश because dirgha will come on in the place of vowels. What is the vowel in the sham? A. So a tasya a bhavati. Tadvat अन्येषां धातूनाम् अपि. Understand? So sham धातोः रूपं किं तर्हि? Please read. क्षमुं शम् उपशमने विवादिः उभयपदी शम प्लस लट शम प्लस तिप शम प्लस श्यन प्लस तिप शाम शाम प्लस य प्लस ति शाम्यति तद्वत् तमु धातोः रूपं वदतु. लट् रूपं. ताम्यति ताम्यति ताम्यतः ताम्यन्ति. तद्वत् तम धातोः रूपं दाम्यति शमु श्राम्यति भ्रमु भ्राम्यति अन्यरूपं किम्? ब्राश ब्लाश भ्रमु क्रमु सूत्रेण शन विकल्प्यते. शन विकल्प्यते इति भ्रमति चेत् भ्रामति. भ्रामति भ्रामति नो भ्रामति भ्रामति इति रूपम् अस्ति वा? क्षमामष्टानां शनि एव दीर्घः न तु षित् परे. भ्रमति एव न तु भ्रामति. किल भ्रमति एव. तेन भ्रामति इति रूपम्. क्षमामष्टानां शनि क्षमामष्टानां शनि एव न तु षित्. अतः वाभ्राश इति सूत्रेण शब् भवति तेन भ्रमति इति रूपं न तु भ्रामति. भ्रामति इति रूपम् अस्ति वा? भवति वा? न भवति. भ्रम इति भुवादिगणधातोः अपि रूपद्वयं भ्रमति भ्रम्यति. भ्रमति भ्रम्यति भुवादि भ्रम धातोः रूपं दिवादि भ्रम धातोः रूपं भ्राम्यति भ्रमति एव न तु भ्रामति. भ्रामति इति रूपम् अशुद्धं भवतु. क्षमु धातोः रूपं काम्यति क्लमु क्लाम्यति क्लं धातोः दीर्घत्वं केन सूत्रेण भवति? शमामष्टां शनि इति सूत्रेण वा? वदतु. न कथं? क्लमु is part of Shamashtanam. किन्तु तत्र अन्यसूत्रम् अस्ति किल? किं तत्? ष्टिवु क्लमु 73 ष्टिवु क्लमु चमां शिति 73 75 73 75 अस्ति. ष्टिवु क्लमां शिति. कृपया एतत् पठतु. प्लीज रीड. यू विल अंडरस्टैंड.
Pramudhatu is included in both the Sutram Rivu Pramudchamam Shiti 7375 and Shamashtanam Dirgaha Shani Oh, yeah. 7376. Okay, okay. Yeah, please read, please read. I thought Pramud this Stivu Klamu comes later. That's why I told like that. Okay, please read, read. Klamu is one of the dhatu in Shamadigana, and also Klamu dhatu will take Shap Pratyaya optionally by Sutram Va Hmm. Brasha Blasha Brahmu Kramu Klamu Trasitroti Lashaha 317. Therefore, the Dirga tone of the dhatu happens when Shit Pratyaya follows whether the Shit is of Shani or Shap. By the Sutram Ishtuvuklamut Chamam Shiti 7375, Klam Dhatu we take Dirga Tvam when Shit Pratyaya follows. Therefore, it is futile to mention it in the Shamadgana. So this is, I don't know from where I took it, from somewhere. So for since 7375, 7375, I think that 7375 Sutram, Stivu Klamu Chama, and 7374 is this sutra. Vashtana Dirga Shani. Shyamashthanam Shani. Therefore, not 7370. Then what I told was correct only. But yeah, yes. So Paratvat 7375 will apply. 7375 will apply. Since 7375 does Dirgatvam when Shittar, and when Shan or the Shap follows, because it is the Shit Prataya. Therefore, it is said here, there is no need to include this Dhatu in Shamadhikara. It is unnecessary. But anyway, this is a small point. Just note it. That much enough. But Tibu Klamam Chamam Shiti iti Sutrena eva Dirgattam Bhavati. अनन्तरं मदी इति ईदित् धातुः तस्य रूपं किम् माद्यति किल माद्यति माद्यतः माद्यति understand. So up to Divadi all sutras all the so now अत्र केचित् धातवः उक्ताः तेषां रूपाणि please read you read. For the dhatus in the Divadgana having Ik Anta or Harsvaik Upada, Purnadi Angakaryam will not happen. Why? Why? Shyam Apitvat. Yes. Why? For Iganta Divadigana धातूनां ह्रस्व इकुपदा दिवादिगणधातूनाम् अङ्गकार्यं न भवति. Why? षण् प्रत्ययेन षण् प्रत्यये परे अङ्गकार्यं न भवति. किमर्थं न भवति वदतु. Why it will not happen? Please answer. उदाहरणार्थं पुष् धातु अस्ति. कुत्र दिवादिगणे पुष् पुष् धातु. उपधावर्णः कः? उ. उकारस्य अङ्गकार्यं किमर्थं न भवति? कुतः न भवति? कस्मात् न भवति? पुष् प्लस शन वदतु. Why Angakari doesn't happen for the Upada letter? Who? Simple. Because this thus
is apit. Sir, No, Xian is apit. why you are talking about your house which is to your neighbor's house? You are talking about only the neighbor house immediately, right? Yes, You yes, can yes. only be disturbed by the noise in the neighbor's house, not in the neighbor of your neighbor's house, right? Who is the neighbor here? Shan is a neighbor. So you have to see Shan, not the other door. Huh? Yes, Shan asti. Shan what? Xian sapit. Apid. Sarvadhatuka apid. Apitvat angakaryam न भवति अतः धातोः रूपं किं पुष् धातोः रूपं Pushyataha. पुष्यतः पुष्यति पुष्यतः पुष्यन्ति पुष्यसि पुष्यतः पुष्यसि पुष्यतः पुष्यत इति रूपम् यदि एषः धातुः भुवादिगणे वर्तते तर्हि किं रूपं वदतु if this dhatu happens to be in first conjugation Oshati. oshati very good right Yes. here it is ling roopam it is done ling roopam वदतु ling roopam मध्यम पुरुष द्विवचन रूपं किं पुष् धातोः Ling, ling rupam. Madhyama Purusha. मध्यम पुरुष द्विवचन रूपं Pushyetam. पुष्य पुष्येः पुष्ये तम् Yes. तदेव अत्र उक्तं तास् इति तस् इति अस्ति तस्य समीपां तान्तन्तामः Tantam. अनन्तरं या सुट्टागम सुट्टागम अनन्तरं सकारस्य लिङ्गः सलोपोऽनन्त्यस्य सूत्रेण अनन्त्यसकारस्य लोपः भवति या अस्ति अतो येह इति सूत्रेण अदन्तादुत्तरस्य या स्थाने य आदेशः कारस्यापि लोपो व्योमनि सूत्रेण लोपः अतः रूपम् इतं पुष्य प्लस इतं पुष्येतम् स्मर्यते रिमेम्बर ऑल दोस थिंग्स yes somewhat Somewhat. yes somewhat but you have to keep practicing इदानीं वदतु नृत् धातोः नृत् अपि दिवादिगणे एव वर्तते तस्य धातोः रूपं किम् उत्तमपुरुष एकवचनरूपं वदतु ईस्टल् उत्तमपुरुष एकवचनरूपम् Anrityam. yes अनृत्यत अनृत्यताम् अनृत्यन् अनृत्यः अनृत्यतम् अनृत्यत अनृत्यम् अनृत्यम् इति रूपम् अत्र किं भवति अनृत्यं प्रत्ययः मस् लन् लकारः लुङ् लङ् लृङ्षु अडुदातः इति सूत्रेण अट्टागम भवति अलादिधातूनाम् अट्टागम अजादिधातूनाम् आटागम आट् अजादीनाम् इति सूत्रेण किन्तु अत्र अलादिधातुः अतः अट् धातुः अट् आगम एव मस् प्रत्ययस्य कः आदेशः किं भवति मस् प्रत्ययस्य तस्तस्तमिपां Tantautamah. रिमेम्बर् सर् तस्तस्तमिपां तान्तन् तामः तेन किं भवति sorry this तस्तस्तमिपां तान्तन् तामः they're doing lung right yeah तस्तस् अनृत्यम् oh this is 1 3 not ekavachan क्षम्यतां अनृत्यम् is ekavachan this is बहुवचन अनृत्यं तस्य समीपं तान्तन् किन्तु अत्र 3 उत्तमपुरुष बहुवचनं सर not ekavachan if it is ekavachanam then तस्य समीपं बहुवचनं वदतु मस् प्रत्ययः अस्ति तत्र
सकारस्य नित्यं लोप स उत्तमस्य सकारस्य उत्तमस्य लोपः भवति। लोपं कृत्वा अनन्तरं किं भवति? अतो दीर्घो यज्ञि यज्ञादो प्रत्यये परे अदन्त अङ्गात् उत्तरस्य अदन्तस्य अङ्गस्य उत्तर अदन्तस्य अङ्गस्य यज्ञादौ प्रत्यये परे अदन्तस्य अङ्गस्य दीर्घ अतो दीर्घो यहि 73101 तेन दीर्घत्वं भवति अनृत्याम इति रूपं। रैट्, रिमेम्बर्, अतो दीर्घो यहि। कैन् चेक् द सूत्र। इदानीं शुच् धातोः लोट् रूपं वदतु। लोट् उत्तमपुरुष बहुवचनं। प्लीस् सी क्लियर्लि। उत्तमपुरुषः बहुवचनं। सुत्याम तत् रूपं शुच्येयं शुच्या वशुच्या। वेरि गुड्। तत्र सारी नाट् उत्तमपुरुष, ऐ सेड् बै मिस्टेक् प्रेसिङ्ग् दिस्। प्रथमपुरुष बहुवचनं। That also I think previous one also I said complete. प्रथमपुरुष बहुवचनं। सुत्यन्तु शुच्यन्तु तकारस्य जोन्तः सूत्रेण अन्तादेशः अनन्तरं टितः आत्मनेपदानां तेरे अनन्तरं एरुः तेन अन्तु भवति किल। सार्वधातुकप्रत्यये परे धातोः शन् प्रत्ययः भवति। शन् अपित्वात् अत्र ह्रस्व इकुपदायाः अङ्गकार्यमपि न भवति। शुच्य प्लस् अन्तु। शुच् धातु शुच्य प्लस् अन्तु। शुच् धातु आत्मनेपदी वा परस्मैपदी? चिन्तयामि परस्मैपदी इति, किन्तु अत्र आत्मनेपदरूपम् उक्तमस्ति। आत्मनेपदे एव टितः आत्मनेपदां टेरे भवति। कथं परस्मैपदी? टितः आत्मनेपदानां टेरे तु आत्मनेपदानां प्रत्ययानामेव। क्षम्यताम्। शुच् धातुः द्रष्टव्यं परस्मैपदी वा आत्मनेपदी वा। यदि धातुः आत्मनेपदे भवति तर्हि टितः आत्मनेपदानां टेरे अनन्तरम् आमेतः भवति। एरुः न भवति, आमेतः भवति। टितः आत्मनेपदानां टेरे अतः अन्ते शुच् धातुः दिवादिग उभयपदी। शुच् धातुः उभयपदी। अत्र आत्मनेपदी रूपं दत्तं भवतु। टितः आत्मनेपदानां टेरे अनन्तरम् आमेतः इति सूत्रेण एकारस्य स्थाने आम् आदेशः तेन शुच्यन्ताम् इति रूपम्। परस्मैपदी रूपं भवति शुच्यन्तु। शुच्यतु शुच्यन्तां शुच्यन्तु। तत्र योऽन्तः सूत्रेण अन्ति अनन्तरम् एरुः सूत्रेण उ शुच्यन्तु इति रूपम्। शुच्यन्तु इति परस्मैपदी रूपं। धातु उभयपदी परस्मैपद रूपम्। अंडर्स्टैंड? अवगम्यते? Yes. Yes. Please note all these dhatus are just for our example only. These dhatus will not undergo angakarya. So with this, Divadigana is Divadiganah samaptah. Pratamaganah Bhuvadiganah api samaptah. Divadiganah api samaptah. Divadigananantaram कः अस्ति? दिवादिगणन्तरं वदतु। आफ्टर the fourth conjugation, sixth conjugation. 1 4 6 10 एते अदन्त एतेषाम् अदन्त अङ्ग इति तिङन्तानां कृते तिङ्प्रत्ययानां कृते अङ्गस्य अन्त्यवर्णः अकारः भवति।
अतः एव अदन्त अङ्गम् तिङन्तानां कृते तिङन्तप्रत्ययानां कृते अदन्त अङ्गं भवति एतेषां धातूनां एतेषां गणानां 1 4 6 10 अतः एव अदन्त अङ्ग इति नाम्ना ज्ञापनं भवति। तुदादिगणः अदन्त अङ्गं भवति तिङन्तानां कृते। कथं? तत्र श प्रत्ययः भवति धातोः परः गणविकरणप्रत्ययः, तेन तिङन्तानां कृते अङ्गम् अदन्ते एव भवति। अतः अदन्त अङ्गम् तुदादिगण धातोः विषये आगामि कक्षायां तस्य तुदादिगणधातूनां पठनं कुर्मः। तुद् इति प्रथमधातुः, तदपि दिवादिगणवत् सुलभः एव, तत्रापि किञ्चित् क्लिष्टं नास्ति। चुरादिगणे किञ्चित् विशेषनियमाः सन्ति, तदेव तत्रैव किञ्चित् क्लिष्टम् अस्ति। तुदादिः तु सरलः एव, easy one, simple one. We will see that in the next class. Okay, any doubts? In the two ganas we have seen, one is the first gana, it's a big gana, huge gana. Second gana is second one what we took was the fourth conjugation. Then we will take Pudari conjugation next class. Okay. Okay. Please go through all the sutras, remember the rules and operations, Angakaryas, Angakarani, Sutrani. Whenever you have time, please go through. The notes are there, notes very clearly mentioned. Please go through. And I have repeated many things many times. Not for boring you, for you to recollect. No, that's why I repeated many times. Yes. Okay, stop here. I appreciate that. It's very good to remember. I keep repeating, I will keep repeating also. I don't know whether it will be boring for you, but I keep repeating. No, it's nice to me. Very good. So in case if you have forgotten, if you have not forgotten, then it's okay. Again, listening, like Vedanta, listening. Just it goes to your head very strong. Like certain things of Sandhi and all, how it is similarly. Okay, fine. Let's stop here. Om Purnamadah Purnamidham Purnamudachyate Purnasya Purnamadhaya Purnamevavashishyate. Om Shanti. Harihi Om Shri Gurubhyo Namaha. Harihi Om. Dhanyavadaha. Please go through all these. Otherwise, will keep building up. One day you will see huge pile. Then you will be afraid to see that again. Okay. Thank you. Dhanyavadaha.